नीरजा भानौट त्रिषष्ट्यधिक एकोनविंशतिशततमे वर्षे सितम्बरमासस्य सप्तमे दिनाङ्के चण्डीगढनगर्यां जाता एषा भारतस्य एका साहसी महिला आसीत्। सा मुम्बईनगर्यां पैन एम एयरलाइन इत्यस्य विमानपरिचालिका एयर होस्टेस आसीत्। तस्याः पिता मुम्बईनगर्यां पत्रकारिता क्षेत्रे कार्यरतः आसीत्। पञ्चशीत्यधिक एकोनविंशतिशततमे वर्षे तस्याः विवाहः अभवत्, किन्तु विवाहस्य अनन्तरं पत्या सह वरदक्षिणासम्बन्धी विवादम् अभवत्, अतः सा पुनः मुम्बईनगरीम् आगतवती। सा अत्र विमानपरिचालिका आसीत्। षडशीत्यधिक एकोनविंशतिशततमे वर्षे सितम्बर मासस्य पञ्चमे दिनाङ्के एतत् विमानं मुम्बईतः न्यूयार्कस्य कृते प्रस्थानं कृतवत्, किन्तु मार्गे कराचीनगर्याम् आतङ्कवादिनः एतस्य विमानस्य अपहरणं कृतवन्तः। नीरजा भानौट एतस्य विमानस्य परिचालिका आसीत्। सा स्वजीवनस्य चिन्तया विना एव सारसपूर्णं कार्यं कृतवती। सा विमानस्य यात्रिकाणां जीवनस्य रक्षां कृतवती। सा पूर्वमेव ततः पलायनं कृत्वा स्वजीवनं रक्षितुं समर्था आसीत्, किन्तु सा साहसं प्रकटय्य अन्येषां रक्षां कृतवती, किन्तु स्वयं वीरगतिं प्राप्तवती। तस्याः एतस्य साहसपूर्णस्य कार्यस्य कृते भारतसर्वकारः तस्यै अशोकचक्रेण सम्मानितं कृतवान्। यदा सा दिवङ्गता तदा सा केवलं 23 वर्षीया आसीत्। केवलं भारतम् एव न अपि तु पाकदेशः अमेरिकादेशः च अपि तस्यै स्वदेशस्य उच्चसम्मानं दत्तवन्तौ। तस्याः जीवनस्य उपरि 16-2000तमे वर्षे एकस्य हिन्दीचलचित्रस्य निर्माणम् अपि अभवत्। सा सर्वेषां कृते एकम् आदर्शं स्थापितवती।